नमस्ते प्रिय प्रेक्षकाः, समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पलस्तीन राष्ट्रे अधीत 20 वर्षाः यावत् स्थगितायाः निर्वाचनप्रक्रियायाः पुनरारम्भं कर्तुं पलस्तीन राष्ट्र अध्यक्षः श्री महमूद अब्बास् विधानसभा निर्वाचनं प्रख्यापितवान्। जनायत्तिरीत्या नवंबर मासस्य 28 दिने वेस्ट बैंक, गसा, पूर्व जेरुसलेम देशेषु विधानसभा प्रतिनिधीन् मतदानद्वारा एव निर्णयेयुः। यदि प्रख्यापितरीत्या च वर्तिष्यति तर्हि 6 वर्षात् परं सम्भाव्यमानं निर्वाचनं भवति इदम्। पालस्तीन राष्ट्रं प्रति साहाय्यमाचरतां विदेशराष्ट्राणां सम्मर्दादेव निर्वाचनप्रक्रियां कर्तुं पलस्तीन राष्ट्र अध्यक्षः श्री महमूद अब्बास् निश्चितवान्। विधानसभा निर्वाचन पश्चात् परं पलस्तीन राष्ट्र अध्यक्ष स्थाने अपि निर्वाचनं करिष्यतीति च सः प्रास्तौत्। अर्बुदरोगचिकित्सारम्भे अत्यन्तं निर्णायकं गवेषण अनुसन्धानं कृत्वा मुम्बै टाटा कैंसर इंस्टीट्यूट अथवा TMC थ्रोम्बोसाइटोपीनिया अथवा रक्ते वर्तमानानां प्लेटलेट संख्यानाम् ऊनत्वं परिहर्तुं पप्पाया इति साधारणवृक्षस्य पत्राणां तैलम् अत्यन्तं फलप्रदरूपेण वर्तिष्यति इति टाटा संघस्य सुप्रधान गवेषण पठनम्। अन्ताराष्ट्र अर्बुद संघस्य औद्योगिक मासिकायाम् एतदनुबन्ध्य प्रबन्धश्च टाटा संघेन लिखितः अस्ति। आयुर्वेदे देशीय वैद्ये च प्लेटलेट्स् सम्बन्धितरोगाणां पप्पाया पत्राणां तैलम् अत्यन्तम् उपकारप्रदं भवति। अधुना एव अर्बुदचिकित्सारङ्गे अस्य शास्त्रीयपरीक्षणद्वारा फलप्राप्तिः लक्ष्यं दर्शयति। धन्यवादः।